नमस्ते प्रिय प्रेक्षकाः सम्प्रति वार्ताः श्रूयन्तां प्रवाचकः डॉक्टर महाराजी। भारतराष्ट्रे स्नातकविभागे वृत्तिराहित्यं सूक्ष्ममिति पठनवृत्तान्तं। पठनात् परं 40% स्नातकाः वृत्तिहीनाः भवन्तीति अस्मिन् सर्वकलाशालायाः पठनवृत्तान्तं सूचयति। പഠനപൂർത്തീകരണാत् परं 15 वयस्कात् 25 वयस्कपर्यन्तं यावत् 40%, 25 वयस्कात् 39 वयस्कपर्यन्तं 20% यावत् वृत्तिहीनाः वर्तन्ते। स्नातकछात्राणां संख्याः क्रमातीतरूपेण वर्धिताः भवन्ति। उन्नतविद्याभ्यासराज्यानां यूनां संख्याः प्रवर्धिताः भवन्ति च। अतीतवर्षादपेक्षया अस्मिन् वित्तवर्षे प्रतिरोध आयव्ययपत्रे 10% वर्धाप्य चैनीस् भरणनेतृत्वम्। अतीतवर्षात् $25 बिलियन् अभिभाव्य $5.2 एव प्रतिरोधसंविधानार्थं व्ययीकरिष्यति। अमेरिका राष्ट्रस्य पश्चात् प्रतिरोधसंविधाने प्रतिरोधव्यये च तिष्ठन्तं चैनाराष्ट्रं प्रतिवर्षं प्रतिरोधमेखलायां वर्धितधनव्ययमेव करोति। विमानवाहिनी नौकाः, नूतननाविकनौकाः, आधुनिकव्योमयानानाम् अत्यन्तं द्रुतगतिनिर्माणः, बृहद्रूपेण सैनिकनवीकरणपद्धत्यश्च पाश्चात्यलोकः संशयदृष्ट्या एव निरीक्षन्ते। धन्यवादः।